नमस्काराः मित्राणि। सिद्धान्तकौमुद्याः वादिप्रकरणपाठस्य अद्य षडधिकशततमः पाठो वर्तते। विगते पाठे कमुकान्तौ इति धातोः लटिलकारे लिटिलकारे च रूपाणि साधितानि अपि निगदितानि अपि। तत्र कमेर्णिङ् अयामन्ताल्वाय्येत् नुष्णुषु इति सूत्रे अपि व्याख्याते। अधुना अस्य धातोः लुडादिषु लकारेषु रूपाणि निगद्यन्ते। लुटि लकारे अणिङ् प्रत्ययपक्षे रूपाणि भवन्ति कामयिता कामयितारौ कामयितारः कामयितासे कामयितासाते कामयिताद्वे कामयिताहे कामयितास्महे कामयितास्महे। णिङ् भावे कम धातोः रूपाणि कमिता कमितारौ कमितारा कमितासे कमितासाते कमिताद्वे कमिताहे कमितास्महे कमितास्महे। एवमेव लृटि लकारे अपि अणिङ् प्रत्ययपक्षे रूपाणि भवन्ति कामयिष्यते कामयिष्येते कामयिष्यन्ते कामयिष्यसे कामयिष्येते कामयिष्यद्वे कामयिष्ये कामयिष्यावहे कामयिष्यामहे। णिङ् भावे कमिष्यते कमिष्येते कमिष्यन्ते कमिष्यसे कमिष्येते कमिष्यद्वे कमिष्ये कमिष्यावहे कमिष्यामहे। तानि एतानि रूपाणि ग्रन्थे लिखितानि कामयिता कमिता कामयिष्यते कमिष्यते। अग्रे लोटि लकारे तत्र अणिङ् प्रत्ययः नित्यं भवति, अतः तत्र एकविधमेव रूपं कामयतां कामयेतां कामयन्तां कामयस्व कामयेथां कामयध्वं कामयै कामयावहै कामयामहै। एवं लङि लकारे अकामयत अकामयेताम् अकामयन्तः अकामयथाः अकामयेताम् अकामयध्वम् अकामये अकाया अकामयावहि अकामयामहि। उपनिषद सूक्तमस्ति सो कामयत बहुस्यां प्रजायेय। सः परमात्मा अकामयत ऐच्छत् कमुकान्तौ वर्तते कान्तिः इच्छा अस्ति, अतः अकामयत इत्यस्य अर्थः ऐच्छत्। लङि रूपाणि उक्तानि अग्रे विधिलिङि कामयेत कामयेयातां कामयेरन् कामयेथाः कामयेयाथां कामयेध्वं कामयेय कामयेवहि कामयेमहि। आशीर्लिङि अणिङ् भवति विकल्पेन, तत्र अणिङ् प्रत्ययपक्षे कामि धातोः रूपाणि कामयिषीष्ट कामयिषीयास्तां कामयिषीरन् कामयिषीष्ठाः कामयिषीयास्थां कामयिषीध्वं कामयिषीध्वम् अन्यन्तम् अङ्गं वर्तते कामय इति, तस्मात् परस्य शीध्वमः
धकारस्य मूर्धन्यादेशो भवति नित्यम् ऋणाशीध्वं लिङ्गतां त्वका। अतः कामैषीध्वम् इत्येव रूपं, न तु कामैषीध्वम् इति। कामैषीय, कामैषी वही, कामैषीमहि। णिंग भाव पक्षे कमिशिष्ट, कमिशीयास्तां, कमिशीरन्, कमिशिष्ठाः, कमिशीयास्तां, कमिशीध्वम्। अत्र ढत्वं न भवति, यतोहि अत्र अङ्गं हिण्णन्तं नास्ति, कम् इति अङ्गमस्ति। कमिशीय, कमिशीवहि, कमिशीमहि। इदानीं लुङि लकारे रूपाणि साधनीयानि, तत्र प्रक्रियायां सूत्राणि उपस्थितानि भवन्ति, तानि व्याख्यातव्यानि सन्ति। कम धातोः कमेर्णिङ् इति नित्यं णिङि प्राप्ते आयादय आर्धातुके वा इति लुङः आर्धातुकत्वात् विकल्पेन णिङ् भवति। णिङ् प्रत्यय पक्षे णिङि परे धातोः उपधायाः अकारस्य वृद्धौ आकारे कामि इति रूपं भवति। तस्य सनाद्यन्ता धातवः इति धातु संज्ञा भवति। कामि इति यः णिङन्तो धातुः, तस्मात् धातोः भूतकाले विवक्षिते लुङ् लकारो भवति। लुङि अडागमो भवति, लुङ् लङ् लृङ् स्वरुदात्तः। लुङः स्थाने प्रथम पुरुषैकवचने आत्मनेपदे तादेशो भवति। अकामि त इति रूपम्। शपं बाधित्वा चलि लुङि इति चलिः प्रत्ययो भवति। चलेः स्थाने चलेः सिच् इति सिजादेशः प्राप्तः अस्ति। तं सिजादेशं बाधित्वा चङादेश विधानार्थं सूत्रं वर्तते। णेश्रीदृसृभ्यः कर्तरि चङ्। णेश्रीदृसृभ्यः इति पंचमी बहुवचनान्तं पदम्। अनिश्च, श्रीश्च, दृश्च, सृश्च इति णेश्रीदृस्रवः। तेभ्यः णेश्रीदृसृभ्यः। णि शब्देन णि इति प्रत्ययः अस्ति। णिङ् निचोः सामान्येन ग्रहणम् अस्ति। णि शब्देन णिङः अपि ग्रहणम् अस्ति, णिचः अपि ग्रहणम् अस्ति। हेतुमति च इति सूत्रेण, सत्यापपाश इत्यादि सूत्रेण णिच् प्रत्ययो भवति, तस्यापि ग्रहणम् अस्ति। ण्यन्तेभ्यः धातुभ्यः णि इति प्रत्ययः अस्ति। प्रत्ययग्रहणे तदन्तग्रहणं भवति। अतः णि शब्देन ण्यन्तो धातुः गृह्यते। अतः अर्थः कर्तव्यः ण्यन्ताद् धातोः। किंच श्री, द्रु, सृ एते धातवः सन्ति श्रेय सेवायाम्। अहित्वात् उभयपदी वर्तते। द्रु गतौ, सृ गतौ एतौ परस्मैपदिनौ स्तः। एभ्यः धातुभ्यः परस्य च्लेः, च्लेः सिच् इति सूत्रात् च्लेः इति षष्ठ्यन्तं पदम् अनुवृत्तम्। अतः अर्थो भवति च्लेः स्थाने किं भवति, चङ् अयम् आदेशो भवति। ण्यन्तेभ्यः श्रेयादिभ्यश्च धातुभ्यः परः यः च्लिः, तस्य च्लेः स्थाने चङ् आदेशो भवति। स च कर्तरि, कर्तरि इति पदं वर्तते सूत्रे। सप्तम्येकवचनान्तं चङ् इति प्रथमैकवचनान्तं। कदा भवति, यदा कर्तरि अर्थे लकारो भवति। लुङ् लकारः यदा कर्तरि अर्थे विहितः तदैव भवति च्लेः स्थाने चङ्।
न तो कर्मणि अर्थे लुङि लकारे च्लेः चङ् भवति, नापि भावे अर्थे लुङि लकारे च्लेः चङ् भवति। जानन्ति भवन्तः लकाराः कर्तरि कर्मणि भावे च भवन्ति। इदानीं कर्तरि लकाराणां प्रक्रिया उच्यमाना वर्तते। कर्तरि अर्थे एव यः लुङ् लकारः तस्मिन् परे च्लेः स्थाने चङ् आदेशो भवति षिजादेशं बाधित्वा। सूत्रस्य अर्थः स्पष्टः सञ्जातः। अतएव वृत्तौ लिखितं वर्तते ण्यन्तात् श्रेयादिभ्यश्च च्लेश्चङ् स्यात् कर्तर्थे लुङि परे। कर्तरि अर्थे विहितो यः लुङ् तस्मिन् लुङि परे। तर्हि च्लेः स्थाने चङ् आदेशे कृते चङि अनुबन्धलोपे नकारस्य हलन्त्यम् इति संज्ञायां चकारस्य चुटु इति संज्ञायां तयोः इतोर्लोपे अकारः तत्र शिष्यते। किं रूपं जातम्? अकामी अत इति रूपं जातम्। तदेव रूपं लिखितम् अस्ति अकाम इ अत इति स्थिते। अस्यां स्थितौ किं किं कार्यं प्राप्नोति इति ध्येयम्। अकामी अत अत्र अकारे अचि परे कामी इत्यत्र यः इकारः तस्य इकारस्य स्थाने यण् प्राप्तः। इको यणचि अजव्यवहित पूर्वस्य इकः इकारस्य स्थाने यण् प्राप्तः। तं प्राप्तं यणं बाधित्वा सार्वधातुकार्धातुकयोः इति गुणः प्राप्तः। आर्धातुक प्रत्ययः अस्ति चङ्, च्लिः आर्धातुकः तस्य आदेशः चङ् आर्धातुकः। तस्मिन् आर्धातुके परे इगन्तो धातुः वर्तते कामी इति, तस्य सार्वधातुकार्धातुकयोः इति गुणः प्राप्तः। तस्य गुणस्य चङः ङित्वात् ङिति च इति निषेधः सञ्जातः। किति गिति किति ङिति च प्रत्यये परे अथवा गित् कित् ङिन् निमित्ते इग लक्षणे ये गुण वृद्धि ते न स्तः। अत्र ङितं चङं निमित्तीकृत्य प्राप्तो यः गुणः तस्य गुणस्य निषेधः सञ्जातः किङिति च इति सूत्रेण। गुणनिषेधे पुनः इको यणचि इति यण् प्राप्तः। तं यणं बाधित्वा अचिष्णु धातु ब्रुवां योरियङौ इति सूत्रेण इवर्णान्तस्य धातोः कामि इत्यस्य अजादौ प्रत्यये परे कः प्राप्तः? इयङ् प्राप्तः। तं इयङादेशं बाधित्वा एरनेकाचो संयोग पूर्वस्य असंयोग पूर्वकत्वात् इकारस्य स्थाने इयङादेशं बाधित्वा यण् प्राप्तः। धात्ववयव संयोग पूर्वो न भवति यः इवर्ण। कामी इत्यत्र इवर्ण इकारः अस्ति, तस्मात् पूर्वः धात्ववयव संयोगः नास्ति, संयोगः एव नास्ति। तर्हि धात्ववयव संयोगः कुतः स्यात्? संयोग पूर्वकत्वाभावात् कामी इति अनेकाचः अंगस्य अजादौ प्रत्यये चङि परे यण् प्राप्तः। एकस्तु यण् प्राप्तः। अपरः णेरಣಿति इति उच्यमानेन सूत्रेण णेर्लोपः अपि प्राप्तः। प्रथमम् इस सूत्रस्य अस्य अर्थः स्पष्टीकरणीयः। णेरಣಿति इति सूत्रस्य अर्थः कः? अत्र पदद्वयं णेः इति
अणि शब्दस्य षष्ठी एकवचनान्तं रूपं द्वितीयम् अनिति इति पदम् अविद्यमानः इट् यस्य स अनिट् तस्मिन् अनिति पदद्वयं वर्तते। अनुवृत्तिः कस्य कस्य भवति आर्धधातुके इति अधिकार सूत्रं वर्तते। तस्य सूत्रस्य अनुवृत्तिरस्ति। किंच अतो लोपः इति सूत्रात् लोपः इति पदम् अनुवर्तनीयम्। द्वयोः पदयोः अनुवृत्तिरस्ति। आर्धधातुके इति विशेष्यम्, अनिति इति अत्र सूत्रे यद् वर्तते तत् तस्य विशेषणं। विशेषणे तदन्त विधिर्भवति, किन्तु वर्णग्रहणे सप्तम्यन्ते सति तदन्त विधिं बाधित्वा तदादि विधिर्भवति। यस्मिन् विधिस्तदादा वल् ग्रहणे अत्र इट रूप वर्णग्रहणम् अस्ति। अनिति इति सप्तम्यन्तं पदं वर्तते। आर्धातुके इत्यपि सप्तम्यन्तं, अतः अनिति इत्यत्र तदादि विधिर्भवति। अतः अनिति इत्यस्य अर्थो भवति अनिदादौ आर्धधातुके। किं भवति अनिदादौ आर्धधातुके परे? उच्यते अणेर् लोपः स्यात्। अणेः इति अत्रैव पदे सूत्रे वर्तते। लोपः इति अनुवृत्तम् उक्तमेव। अणेः इत्यस्य सम्बन्धः लोपः इति पदेन सह कर्तव्यः। अतः सूत्रस्य अर्थो भवति अनिदादौ आर्धधातुके प्रत्यये परतः अणेः लोपो भवति। अत्रापि अणेः इति पदेन अणिङ्निचोः उभयोः ग्रहणम्। यथा अणिश्री दुस्रुभ्य इति सूत्रे तथैव अत्रापि सूत्रे अणि शब्देन अणिचश्च अणिङश्च उभयोः सामान्यतया ग्रहणं वर्तते। अनेन सूत्रेण अणेः इकारस्य लोपो विधीयते। सूत्रमिदं अत्र वक्ष्यमाणे रूप विवरण वाक्ये घटनीयम्। किमस्ति? अ कामी अ त। अत्र णिङ् अस्ति, कामी इत्यत्र इकारः, तस्मात् परः आर्धधातुक प्रत्ययः अस्ति चङ्, स च अनिदादिः। चङ् इत्यत्र अकारः अवशिष्टः, तस्य तु इडागम प्रसंगो नास्ति। इडागमस्तु भवति वलादेः आर्धधातुकस्य। वलादित्वाभावात् अत्र इडागमस्य काचन कथैव नास्ति। अनिदादिः आर्धधातुक प्रत्ययः अस्ति चङ्, तस्मिन् चङि परे णिः अस्ति कामी इत्यत्र इकारः। तस्य इकारस्य अनेन सूत्रेण लोपः अपि प्राप्तः। कार्यद्वयं प्राप्तम्। एरनेकाचो संयोग पूर्वस्य इत्यनेन इकारस्य यण् प्राप्तः। अणेर् अनिति इति सूत्रेण इकारस्य लोपोऽपि प्राप्तः। तत्र कार्यद्वये प्राप्ते सति किं कर्तव्यं? कार्यं तु एकमेव भविष्यति। किं कार्यं भविष्यति? तर्हि उच्यते परत्वात् लोपं बाधित्वा यण् प्राप्तो भविष्यति। यतो हि नेरनिति इति सूत्रापेक्षया एरनेकाचो संयोग पूर्वस्य इति सूत्रं परं वर्तते। षष्ठस्य चतुर्थे एव पादे इदमपि सूत्रं तत्रैव परं सूत्रं वर्तते। अचिष्णु धातु ब्रुवाम योरि मुगौ इति इयं विधायकम् तदपवाद भूतम् एरनेकाचो संयोग पूर्वस्य इति यण् विधायकम्।
का संख्या वर्तते एरनेकाचो संयोग पूर्वस्य इत्यस्य द्व्यशीतितमम् इदं वर्तते एकपञ्चाशत्तमम् तत्परं वर्तते यण विधायकम् अतः परत्वात् यण प्राप्तः परम इष्टस्तु अस्ति लोप एव अतः वार्तिककृता अत्र लोप विधानार्थं वार्तिकं विहितम् तदेव उच्यते ग्रंथकारेण परत्वात् एरनेकाचः इति अणि प्राप्ते अणेरनिति इति लोपं बाधित्वा एतत् सूत्रापेक्षया परम वर्तते एरनेकाचः इति सूत्रम् अतः परत्वात् एरनेकाचः इति सूत्रेण अत्र यण प्राप्तः अस्ति तस्य यणः बाधनार्थं यणं बाधित्वा लोप विधानार्थं वार्तिककृता वार्तिकं विरचितम् तद् वार्तिकम् उद्ध्रियते किमस्ति वार्तिकम् ण्यल्लोपा वियङ् गुण वृद्धि दीर्घेभ्यः पूर्व विप्रतिषेधेन इति वार्तिकम् ण्यल्लोपौ इयङ् गुण वृद्धि दीर्घेभ्यः पूर्व विप्रतिषेधेन भवति विप्रतिषेधे परम कार्यम इति सूत्रे परम इत्यस्य इष्टम इत्यर्थः यत्र परम इष्टम तत्र परम कार्यम अयत्र पूर्वम एव इष्टम तत्र पूर्व विप्रतिषेधेन पूर्वम एव कार्यम करणीयं भवति कुत्र कुत्र पूर्वम इष्टम इति वार्तिककाराः व्याचक्षते वार्तिक विधानेन अनेन वार्तिकेन उच्यते ण्यल्लोपौ णिश्च अत् च ण्यतौ ण्यतोः लोपौ ण्यल्लोपौ अर्थात णिलोपः अल्लोपश्च णिलोपस्तु णेरण्ति इति सूत्रेण विहितः अल्लोपः अतोलोपः इति सूत्रेण विहितः अतोलोपः इति सूत्रेण विहितः अल्लोपः णेरण्ति इति सूत्रेण विहितः णिलोपश्च एतौ उभौ लोपौ उभावपि एतौ विधि भवतः पूर्व विप्रतिषेधेन कानि कानि कार्याणि बाधित्वा उच्यते इयं यण गुणः वृद्धिः दीर्घः एतानि पंच कार्याणि बाधित्वा पंच विधयः सन्ति इयं विधि जिष्णु धातु ब्रुवाम योरि गौ इति सूत्रेण प्राप्तो विधिः यण विधिः एरनेकाचो संयोग पूर्वस्य इति सूत्रेण प्राप्तः यण विधिः गुण विधिः सार्वधातु कार्ध धातु कयोः इति सूत्रेण प्राप्तः गुण विधिः वृद्धि विधिः अचो इणिति इति सूत्रेण प्राप्तः वृद्धि विधिः दीर्घ विधिश्च अकृत सार्वधातु कयोर दीर्घः इति सूत्रेण प्राप्तः दीर्घ विधिश्च एते पंचापि विधयः यद्यपि णिलोपापेक्षया अल्लोपापेक्षया च परे सन्ति परत्वात् णिलोपं बाधित्वा अल्लोपं च बाधित्वा एते पंचापि विधयः प्राप्नुवन्ति किन्तु एतेषु सत्सु रूपाणि न सिद्ध्यन्ति अतः एतान् विधीन् पंचापि बाधित्वा पूर्व विप्रतिषेधेन
णिलोपः एव भवति अल्लोप एव च भवति। तत्र इदं ध्यातव्यं यत् णिलोपः इयङादीन् पंचापि विधीन् बाधित्वा पूर्व विप्रतिषेधेन प्रवर्तते। परं दीर्घः इयङादीन् पंचान् सर्वान् विधीन् न बाधते, यतो हि तद् विषये इयङः यणः गुणस्य च प्राप्तिरेव नास्ति, अपितु ययोः प्राप्तिरस्ति कयोः वृद्धि दीर्घयोः, तौ वृद्धि दीर्घौ बाधित्वा पूर्व विप्रतिषेधेन अल्लोपः प्रवर्तते। णिलोपः इयङादीन् पंचापि विधीन् परान् अपि बाधित्वा पूर्व विप्रतिषेधेन प्रवर्तते। सर्वेषाम् उदाहरणानि अत्रैव ग्रन्थे प्रदर्शितानि सन्ति, अग्रे व्याख्यास्यन्ते। अल्लोपस्तु दीर्घं वृद्धिं च बाधित्वा पूर्व विप्रतिषेधेन प्रवर्तते इति अस्य वार्तिकस्य अर्थः सरलः सञ्जातः। अनेन वार्तिकेन परम अपि यणं बाधित्वा अत्र अकामी अत इत्यस्यां दशायां णेरण्िति इति सूत्रेण लोपो विधेयः। कस्य लोपो भवति? णेः इकारस्य लोपो भवति। इकार लोपे कृते किं रूपम् अवशिष्टम्? अकाम अत। तत्र चङि इति सूत्रेण धातुर्द्वित्वं भविष्यति वक्ष्यते अग्रे। धातुर्द्वित्वे कृते अभ्यास कार्ये कृते संबद्ध भावे दीर्घे च कृते पक्षे संबद्ध भावा भावे अचकमत इति रूपं भविष्यति। असंबद्ध भाव पक्षे अचिकमत इति रूपद्वयं साधयिष्यते। सा प्रक्रिया दीर्घा अस्ति। अत्र समयाभावात् अत्रैव विरामो विधेयः। ओम शांति शांति शांति।